ॐ श्रीरामेश्वराय नमः ॐ श्री नागेश्वराय नमः ॐ श्रीविश्वेश्वराय नमः ॐ श्रीद्रयम्बेहेश्वराय नमः ॐ श्री केदारीश्वराय नमः ॐ श्री गुसृणेश्वराय नमः ॐ नमः शिवाय ॐ नमः शिवाय शिवाय नम ॐ श्रसोमनाधीश्वराय नमः ॐ श्रीमल्लिकार्जुनेश्वराय नमः ॐ श्रीकालेश्वराय नमः ॐ श्री मगागालेश्वराय नमः ॐ श्री ॐकारमलेश्वराय नमः ॐ श्री वैद्यभीमशङ्करेश्वराय नमः ॐ श्रीरामेश्वराय नमः ॐ श्रीनागेश्वराय नमः ॐ श्रीविश्वेश्वराय नमः ॐ श्रीद्रयम्बेहेश्वराय नमः ॐ श्री नमः ॐ श्रीगुसृणेश्वराय नमः ॐ ॐ नमः शिवाय ॐ नमः शिवाय श शिवाय नम ॐ श्री सोमनाधीश्वराय नमः ॐ श्रीमल्लिगार्जुनेश्वराय नमः ॐ श्रीकालेश्वराय नमः मगागालेश्वराय नमः ॐ श्री ओङ्कारमलेश्वराय नमः ॐ श्री वैद्यभीमसङ्क्रेश्वराय नमः ॐ श्री रामेश्वराय नमः ॐ श्री नागेश्वराय नमः ॐ श्रीविश्वेश्वराय नमः ॐ श्रीद्रयम्बेहेश्वराय नमः ॐ श्री केदारीश्वराय नमः ॐ श्रीगुसृणेश्वराय नमः ॐ ॐ ॐ नमः शिवाय ॐ नमः शिवाय शिवाय नमः ॐ श्री सोमनाधीश्वराय नमः ॐ श्री मल्लिकार्जुनेश्वराय नमः ॐ श्रीकालेश्वराय नमः ॐ श्री मगागालेश्वराय नमः ॐ श्री ओङ्कारमलेश्वराय नमः ॐ श्री वैद्यभीमसङ्क्रेश्वराय नमः